सर्वभूत दया परा रक्ष रक्षा महाबाहु शास्तारं त्वां नमाम्यहम् लोकवीर्यं महापूज्यं सर्वरक्षाकरं विभुं पार्वती हृदयानंदं शास्तारं प्रणमाम्यहम् विप्रपूज्यं विश्ववंद्यं विष्णुशंभु प्रियं सुतं क्षिप्रप्रसादनिरतं शास्तारं प्रणमाम्यहम् मत्तमातंगगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम् अस्मत्कुलेश्वरं देवं अस्मच्छत्रुविनाशनं अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहम् पाण्डेशवंशतिलकं भारती केली विग्रहं आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम् पञ्चरत्नाख्यमेतद्यो नित्यं शुद्धः पठेन्नरः तस्य प्रसन्नो भगवान् शास्तारं प्रणमाम्यहम् अरुणोदय संकाशं नीलकुण्डलधारिणं नीलांबरधरं देवं वंदेहं ब्रह्मनंदनं चापबाणं वामहस्ते रौप्यवेतनरज्ञदक्षिणे विलसत्कुण्डलधरं वंदेहं विष्णुनंदनं व्याघ्रारूढं रक्तनेत्रं स्वर्णमाला विभूषणं वीराटधरं देवं वंदेहं विष्णुनंदनं किंकिणीदण्ड्यान सद्भूषं पूर्णचंद्रनिभाननं किरातरूपशास्तारं वंदेहं पाण्ड्यनंदनं भूतभेतालसंसेव्यं काञ्चनाद्रिनिभाननं मणिकंठमिति ख्यातः वंदेहं शक्तिनंदनं यस्य धन्वंतरी माता पिता रुद्रोऽभिषक्नमः शास्तारं त्वामहं वंदे महावैद्यं दयानिधिं इति श्री अय्यप्प स्तुतिः सं दया परा रक्ष रक्षा महाबाहु शास्तारं त्वां नमाम्यहम् लोकवीर्यं महापूज्यं सर्वरक्षाकरं विभुं पार्वती
भवती हृदयानन्दं शास्तारं प्रणमाम्यहम्। विप्रपूज्यं विश्ववंद्यं विष्णुशंभुप्रियं सुतं क्षिप्रप्रसादनिरतं शास्तारं प्रणमाम्यहम्। मत्तमातंगगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम्। अस्मत्कुलेश्वरं देवं अस्मच्छत्रुविनाशनं अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहम्। पाण्डेशवंशतिलकं भारतीकेणिविग्रहम् आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम्। पञ्चरत्नाख्यमेतद्यो नित्यं शुद्धः पठेन्नरः तस्य प्रसन्नो भगवान् शास्तारं प्रणमाम्यहम्। अरुणोदयसङ्काशं नीलकुण्डलधारिणं नीलाम्बरधरं देवं वन्देहं ब्रह्मनन्दनम्। चापबाणं वामहस्ते रौप्यवेतनरज्ञदक्षिणे विलसत्कुण्डलधरं वन्देहं विष्णुनन्दनम्। व्याघ्रारूढं रक्तनेत्रं स्वर्णमाला विभूषणं वीराटधरं देवं वन्देहं विष्णुनन्दनम्। किङ्किणिदण्ड्याणसद्भूषं पूर्णचन्द्रनिभाननं किरातरूपशास्तारं वन्देहं पाण्ड्यनन्दनम्। भूतभेतालसंसेव्यं काञ्चनाद्रिनिभाननं मणिकण्ठमिति ख्यात वन्देहं शक्तिनन्दनम्। यस्य धन्वन्तरी माता पिता रुद्रोऽभिषक्नमः शास्तारं त्वामहं वन्दे महावैद्यं दयानिधिम्। इति श्री अय्यप्पस्तुतिः सं दया परा रक्ष रक्षा महाबाहु शास्तारं त्वां नमाम्यहम्। लोकवीर्यं महापूज्यं सर्वरक्षाकरं विभुं पार्वती हृदयानन्दं शास्तारं प्रणमाम्यहम्। विप्रपूज्यं विश्ववंद्यं विष्णुशंभुप्रियं सुतं क्षिप्रप्रसादनिरतं
शास्तारं प्रणमाम्यहम्। मत्तमातङ्गगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम्। अस्मत्कुलेश्वरं देवं अस्मच्छत्रुविनाशनम् अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहम्। पाण्डेशवंशतिलकं भारतीकेणिविग्रहम् आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम्। पञ्चरत्नाख्यमेतद्यो नित्यं शुद्धः पठेन्नरः तस्य प्रसन्नो भगवान् शास्तारं प्रणमाम्यहम्। अरुणोदयसङ्काशं नीलकुण्डलधारिणं नीलाम्बरधरं देवं वन्देहं ब्रह्मनन्दनम्। चापबाणं वामहस्ते रौप्यवेतनरज्ञदक्षिणे विलसत्कुण्डलधरं वन्देहं विष्णुनन्दनम्। व्याघ्रारूढं रक्तनेत्रं स्वर्णमालाविभूषणं वीराटधरं देवं वन्देहं विष्णुनन्दनम्। किङ्किणिदण्ड्याणसद्भूषं पूर्णचन्द्रनिभाननं किरातरूपशास्तारं वन्देहं पाण्ड्यनन्दनम्। भूतभेतालसंसेव्यं काञ्चनाद्रिनिभाननं मणिकण्ठमिति ख्यात वन्देहं शक्तिनन्दनम्। यस्य धन्वन्तरी माता पिता रुद्रोऽभिषग्नमः शास्तारं त्वामहं वन्दे महावैद्यं दयानिधिम्। इति श्री अय्यप्पस्तुतिः सम्